हरि बोला, हरि बोला, हरि बोला। पश्यन्तात्मानवस्थितौ शक्नो प्राकृतात्मानो नैव पश्यन्ति चेतसः गदादित्वं गतं तेजो जगदभासयतेऽखिलो यच्छं रामसि यच्चाग्रो तत्तेजो विद्धि मामगो यामा विश्वज भूतानि धारयामहमोजसा उष्णामीचौषधिः सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानः समायुक्ता पचमन्यं चतुर्विधः सर्वश्च चाहं हृदि सन्निविष्टो मतस्पति ज्ञानपपोहनं च वेदैश्च सर्वैरहमेव विद्यो वेदान्तकृद्वेदविदेव चाह द्वावैमो पुरुषो